नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः षोडशतमः श्लोकः अहमत्र पठामि। नात्यस्नस्तु योगोऽस्ति न चैकेकान्तमनस्नतः न चादिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। अथ श्लोकस्य पदच्छेदः। न अत्यस्नतः तु योगः अस्ति न च एकान्तम् अनस्नतः न च अधिस्वप्नशीलस्य जाग्रतः न एव च अर्जुन। अनन्तरमन्वयः। हे अर्जुन, योगः तु अत्यस्नतः न अस्ति, एकान्तम् अनस्नतः च न, अधिस्वप्नशीलस्य च न, जाग्रतः च न एव। अन्ते आशयश्च। भगवान् कृष्णमित्थम् अर्जुनं प्रति उपदिशति। भो अर्जुन, अमिताशनस्य अनमिताशनस्य अत्यन्तं स्वपनशीलस्य अत्यन्तं जाग्रतशीलस्य च योगं न सिद्ध्यतीति श्लोकस्य सारांशः। धन्यवादः।